अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। दिल्ली स्थितं रक्तदुर्गं निकषा कारयाने विस्फोटाक्रमणम्। 8 जनानां मृत्युः। राष्ट्रपतिना उपराष्ट्रपतिना अथ प्रधानमन्त्रिणा प्रकटितं दुःखम्। प्रधानमन्त्री केन्द्रीय गृहमन्त्रिणा समं संवादं कृत्वा घटनां समीक्षितवान्। केन्द्रीय गृहमन्त्री अमित शाहः दिल्ली विस्फोटाक्रमणम् अभिलक्ष्य अद्य वरिष्ठाधिकारिभिः समं कुर्यात् महत्वपूर्णां मन्त्रणाम्। अमित शाहः घटनास्थलं समीक्षितवान्, चिकित्सालयं च उपेत्य व्रणितानां स्थितिं पृष्टवान्। अन्वेषणे संलग्नानि अभिकरणानि अनेकेषु राज्येषु सञ्चेतना तत्र प्रसारितं गता। प्रधानमन्त्री नरेन्द्र मोदी अद्य भूटान देशं गच्छति। भूटान देशस्य चतुर्थराज्ञः जिग्मे सिंगे वांगचुक इत्येतस्य 70तमीं जयन्तीमुपलक्ष्य आयोज्यमाने समारोहे भवेत् सम्मिलितः। भूटान देशस्य प्रधानमन्त्रिणा समं कुर्यात् असौ मेलनमपि। बिहार विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय अद्य स्यात् मतदानम्। 20 जनपदानां 22,100 आसनेषु समाचर्येत मतदानम्। निष्पक्षं शान्तिपूर्णं च मतदानं समाचर्येत, तदर्थं कृतङ्गताः सुरक्षायाः व्यापकाः प्रबन्धाः। अपि च जम्मूकश्मीरारक्षिबलेन कृतं बृहत्तमं कार्याचरणम्। अन्ताराष्ट्रिय आतङ्किजालस्य मिथ्यात्वं प्रकाशितं गतम्। फरीदाबादतः प्रभूतमात्रायां विस्फोटकानि शस्त्राणि च अधिकृतानि। अनेके निगडिताः। विदेशिसमूहेन समं सम्पर्के आसीत् समूहः। साम्प्रतं वार्ताः विस्तरेण। राष्ट्रिय राजधानी स्थितं रक्तदुर्गं निकषा गतसायं कारयाने दुरापादिते विस्फोटाक्रमणे प्रायः 8 जनाः मृतं गताः। अनेके अन्ये च व्रणिताः जाताः। मेट्रो स्थात्रं निकषा अवरुद्धे कारयाने सहसा जाते विस्फोटेन अनेकानि यानानि दग्धानि। कारयानम् एतत् हरियाणा राज्यस्य आसीत्। दुर्घटनायाः अनन्तरं निकटवर्ति क्षेत्राणि सञ्चेतितानि सन्ति। तावत् आरक्षिबलैः दुर्घटनास्थलं नियन्त्रितम् अस्ति। अत्रान्तरे प्रधानमन्त्री नरेन्द्र मोदी विस्फोटाक्रमणस्य अनन्तरं केन्द्रीय गृहमन्त्रिणा अमित शाहेन समं संवादं समाचर्य स्थितिं समीक्षितवान्। तत्रैव गृहमन्त्री अमित शाहः दिल्ल्याः आरक्षिप्रमुखैः केन्द्रीयान्वीक्षणाभिकरणैः च समं संवादं कृत्वा त्वरितप्रभावेण घटनास्थलम् उपेत्य कार्याचरणं सम्पादयितुं निर्देशं प्रदत्तवान्। तावत् दिल्ल्यां जातं विस्फोटाक्रमणम् अभिलक्ष्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवती यत् दिल्ल्यां जाते विस्फोटाक्रमणे मृतान् परिजनान् अथ मित्राणि प्रति मदीयाः संवेदनाः। अहं व्रणितानां शीघ्रस्वस्थतायै प्रार्थनां करोमि। तावत् दिल्ली स्थिते रक्तदुर्गे जातं दुर्घटनाम् आलक्ष्य उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अपि शोकं प्रकाशितवान्। असौ कथितवान् यत् दुर्घटनां श्रुत्वा अत्यन्तं दुःखितः अस्मि। मदीयाः संवेदनाः मृतकजनानां परिवारैः समं सन्ति। उपराष्ट्रपतिः व्रणितानां शीघ्रं स्वास्थ्यलाभाय प्रार्थनां कृतवान्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी अपि विस्फोटे मृतकान् प्रति स्वीयाः संवेदनाः व्यक्तवान्। व्रणितानां शीघ्र स्वास्थ्यलाभाय कामनां च कृतवान्। प्रधानमन्त्री मोदी एक्स इत्यत्र प्रकाशिते स्वीये संवेदना सन्देशे लिखितवान् यत् दिल्ल्यां जाते विस्फोटाक्रमणे येषां परिवारः निधनं गतः तान् प्रति मदीयाः संवेदनाः। व्रणिताः जनाः शीघ्रातिशीघ्रं स्वस्थाः भवेयुः।
प्रभावितानां जनानाम् अधिकारिणः सहायतां कुर्वन्तः सन्ति। अहं गृहमन्त्रिणम् अमितशाहेन समम् अन्याधिकारिभिः च समं संवादं समाचर्य स्थितिं समीक्षितवान्। तावत् दिल्लीस्थिते रक्तदुर्गे जातस्य विस्फोटाक्रमणस्य अनन्तरं केन्द्रीयः गृहमन्त्री अमितशाहः घटनास्थलम् उपेत्य स्थितिं समीक्षितवान्। इतः पूर्वं केन्द्रीय गृहमन्त्री अमितशाहः चिकित्सालयं गत्वा व्रणितानां स्थितिं पृष्टवान्, तेषां शीघ्रस्वास्थ्यकामनां च कृतवान्। तत्रैव केन्द्रीय गृहमन्त्री अमितशाहः दिल्ल्यां जातं विस्फोटाक्रमणम् अभिलक्ष्य उक्तवान् यत् अस्याः घटनायाः सर्वविधरूपेण निरीक्षणकार्यं भवति। तावत् केन्द्रीय गृहमन्त्री प्रोक्तवान् यत् प्रधानमन्त्रिणे नरेन्द्रमोदिने अपि सर्वाः सम्बद्धाः सूचनाः प्रदत्तं गताः। अनुक्रमं तावत् अमितशाहः अद्य गृहमन्त्रालये वरिष्ठाधिकारिभिः समं महत्वपूर्णोपवेशनं कुर्यात् इत्यवधेयम्। धमाके की सूचना आने के बाद तुरंत ही माननीय प्रधानमंत्री जी का मुझे फोन आया था। उसके बाद प्राथमिक इंफॉर्मेशन लेकर मैंने प्रधानमंत्री जी को भी ब्रीफ किया है और कल एक बड़े सवेरे ही सीनियर लोगों की टीम के साथ गृह मंत्रालय में बैठक कर इसकी डिटेल जांच की जाएगी। हम सभी एंगल्स को ओपन रखकर सभी दृष्टि से जांच कर रहे हैं। प्रधानमंत्री नरेंद्र मोदी अद्य प्रभृति भूटान देशस्य द्विदिवसीय यात्रार्थं गच्छेत्। तत्र हि प्रधानमंत्री भूटान देशस्य चतुर्थराज्ञः जिग्मे सिंगे वांगचुक इत्येतस्य 70तमे जयन्त्यवसरे आयोज्यमाने समारोहे सम्मिलितः भवेत्। तदनु प्रधानमंत्री नरेंद्र मोदी भूटान देशस्य प्रधानमन्त्रिणं शेरिंग तोब्गे इत्येतम् अपि सम्मिलेत्। एतेन सहैव प्रधानमंत्री मोदी वैश्विक शान्ति प्रार्थना महोत्सवे अपि सहभागितां कुर्यात्। अथ भगवतः बुद्धस्य पवित्रावशेषाणां पूजामपि कुर्यात्। निर्वाचनवार्तायां बिहार विधानसभा निर्वाचनस्य द्वितीयचरणगतं मतदानम् अद्य केषुचित् एव कालेषु समारभते। तावत् एतस्मिन् द्वितीये अन्तिमे च चरणे 22,100 आसनेभ्यः मतदानं भवेत्। निर्वाचनायोगानुसारम् आहत्य 2,300 संख्याकाः प्रत्याशिनः नैर्वाचनिकरणे विराजमानाः सन्ति। तावत् निष्पक्षं शान्तिपूर्णं च मतदानं विधातुं तत्र राज्ये सुरक्षायाः व्यापकाः प्रबन्धाः कृतं गताः। अंगोलादेशस्य आधिकारिके यात्रावधौ राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ऐतिहासिकस्य सेंट माइकल इत्याख्यस्य दुर्गस्य भ्रमणं कृतवती। अयं हि दुर्गः अंगोलादेशस्य राजधान्यां लुआण्डा नगरे स्थितः अस्ति, अथ देशस्य प्रमुखेषु ऐतिहासिकस्थलेषु अन्यतमः अस्ति इति। तत्र हि राष्ट्रपतिवर्या दर्शकदीर्घपुस्तके हस्ताक्षरमपि कृतवती। संस्कृतभारती गतेभ्यः प्रायः 4 दशकेभ्यः संस्कृतस्य पुनरुत्थानकार्ये नियतरूपेण प्रयतमाना अस्ति। संस्कृतभारत्याः अखिलभारतीयम् अधिवेशनं संस्कृतभारत्याः बहुषु कार्येषु अन्यतमम् अस्ति। अस्मिन् वर्षे एषः कार्यक्रमः तमिलनाडुराज्यस्य कोयम्बतूर् नगरस्थे अमृता विश्वविद्यापीठे नवम्बर् मासस्य 7 दिनाङ्कात् 9 दिनाङ्कपर्यन्तं प्राचलत्। अस्मिन् अधिवेशने भारतस्य सर्वेभ्यः राज्येभ्यः प्रायः 300 जनाः भागं गृहीतवन्तः। इंडोनेशिया, दुबई इत्यादिभ्यः देशेभ्यः अपि प्रतिनिधयः अस्मिन् अधिवेशने उपस्थिताः आसन्। एतस्मिन् अधिवेशने तावत् विविधाः सांस्कृतिककार्यक्रमाः अपि प्रस्तुतं गताः। अधिवेशने राष्ट्रीय स्वयंसेवक संघस्य सरकार्यवाहः उक्तवान् यत् सर्वैः संस्कृतभाषया भाषणं करणीयं, न तु संस्कृतभाषाविषये भाषणं भवेत् इति। अधिवेशनस्य अंगत्वेन भारतीयज्ञानपरम्पराम् अधिकृत्य काचित् प्रदर्शनी अपि अत्र समायोजितं गता, यत्र 20 संस्थाः प्रदर्शनीं स्थापितवन्तः।
प्रदर्शिन्याः उद्घाटनं डॉक्टर MD श्रीनिवासः अथ अन्ये गणमान्याः अतिथयः च अकुर्वन्। अधिवेशने अत्र हैदराबादस्थस्य भारतीय प्रौद्योगिकी संस्थानस्य निदेशकः डॉक्टर श्रीनिवासमूर्तिः संस्कृतस्य महत्त्वं सविस्तरं प्रकाशितवान्। All the treasure of India, scientific treasure of India, is all written in Sanskrit, and many of our scriptures which talk about our science and technology of India are all written in Sanskrit. So, and many times people know that when you learn from a translated version, you don't get a complete picture of it. So, knowing it directly is very important from the actual original text. कार्यक्रमे अस्मिन् चमुकृष्ण शास्त्री वर्यः, केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडी वर्यः, भारतीय ज्ञान परंपरा विभागस्य निदेशकः डॉक्टर गंटि सूर्यनारायण मूर्तिः अथ विविधानां विश्वविद्यालयानाम् अन्ये अपि कुलपतयः, भारतीय ज्ञान परंपरा क्षेत्रेषु विद्यमानाः गणमान्याः च उपस्थिताः आसन्। पुनरेकवारं प्रवाहि वार्ताः श्रूयन्ताम्। दिल्ली स्थितं रक्तदुर्गं निकषा कारयाने विस्फोटाक्रमणम्, 8 जनानां मृत्युः, राष्ट्रपतिना उपराष्ट्रपतिना अथ प्रधानमन्त्रिणा प्रकटितं दुःखम्। प्रधानमन्त्री केन्द्रीय गृहमन्त्रिणा समं संवादं कृत्वा घटनां समीक्षितवान्। केन्द्रीय गृहमन्त्री अमित शाहः दिल्ली विस्फोटाक्रमणम् अभिलक्ष्य अद्य वरिष्ठाधिकारिभिः समं कुर्यात् महत्त्वपूर्णां मन्त्रणाम्। अमित शाहः घटनास्थलं समीक्षितवान्, चिकित्सालयं च उपेत्य असौ व्रणितानां स्थितिं पृष्टवान्। अन्वीक्षणे संलग्नानि अभिकरणानि, तत्र अनेकेषु राज्येषु सञ्चेतना अपि प्रसारितं गता। प्रधानमन्त्री नरेन्द्र मोदी अद्य भूटान देशं गच्छति। भूटान देशस्य चतुर्थराज्ञः जिग्मे सिंगे वांगचुक इत्येतस्य 70तमीं जयन्तीमुपलक्ष्य आयोज्यमाने समारोहे भवेत् सम्मिलितः। भूटान देशस्य प्रधानमन्त्रिणा समं कुर्यात् असौ मेलनम्। बिहार विधानसभा निर्वाचनस्य द्वितीयान्तिमचरणाय अद्य स्यात् मतदानम्। 20 जनपदानां 22,100 आसनेषु समाचर्येत मतदानम्। तत्र निष्पक्षं शान्तिपूर्णं च मतदानं समाचर्येत। एतदर्थं कृतङ्गताः सुरक्षायाः व्यापकाः प्रबन्धाः। अन्ते तावत् जम्मू-कश्मीर आरक्षिबलेन कृतं बृहत्तमं कार्याचरणम्। अन्ताराष्ट्रिय आतङ्किजालस्य मिथ्यात्वं प्रकाशितम्। फरीदाबादतः प्रभूतमात्रायां विस्फोटकानि शस्त्राणि च अधिकृतानि। अनेके अन्ये निगडिताः। विदेशीसमूहेन समं सम्पर्के आसीत् एषः समूहः। एतेन सहैव एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।